सान्द्रानन्दतनोहरे ननु पुरा दैवासुरे सङ्गरे त्वत्कृता अपि कर्मशेषवशतो एतेन याता गतिं तेषां भूतलजन्मनां दितिभुवां भारेण दूरार्दिता भूमिः प्राप विरिञ्चमाश्रितपदं देवैपुरैवागतैः हा हा दुर्जन भूरिभारमथितां पाथो निधौ पातुकाम् एतां पालय हन्त मे विवशतां सम्पृच्छ देवानिमान् इत्यादि प्रचुरप्रलापविवशाम् आलोक्य धाता महीं देवानां वदनानि वीक्ष्य परितो दध्यौ भवन्तं हरे ऊचे चाम्बुजभूरमूनयिसुराः सत्यं धरित्र्या वचो नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः सर्वे शर्वपुरःसरावयमितो गत्वा पयो वारिधिं नत्वा तं स्तुमहे जवादिति ययुः साकं तवाकेतनं ते मुग्धानिलशालिदुग्धजलधेः तीरं गताः सङ्गताः यावत् त्वत्पदचिन्तनैकमनसः तावत् सपाथो जभूः त्वद्वाचं हृदये निशम्य सकलान् आनन्दयन्नोचिवान् आख्यातः परमात्मना स्वयमहं वाक्यं तदा कर्ण्यतां जाने दीनदशामहं दिविशदां भूमेश्च भीमैर्नृपैः तक्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवावृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्थमिति त्वदीयवचनं पाथो जभूरुचिवान् श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापितः स्वान्तेष्वीश गतेषु तावककृपापीयूषतृप्तात्मसु विख्याते मथुरापुरे किल भवत्सान्निध्यपुण्योत्तरे धन्यां देवकनन्दनामुदवहद्राजा सशूरात्मजः उद्वाहावसितौ तदीयसहजः कंसोऽथ सम्मानयन् एतौ सूततया गतः पथिरथे व्योमोत्थया त्वद्गिरा अस्यास्त्वामतिदुष्टमष्टमसुतो हन्तेति हन्तेरितः सन्त्रासाः स तु हन्तुमन्तिकगतां तन्वीं कृपाणीमधात् गृह्णानश्चिकुरेषु तां खलमतिः शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथयातो गृहान् आद्यं त्वत्सहजं ततार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरे कदा तावत्त्वन्मनसैव नारदमुनिः प्रोचेश भोजेश्वरं योऽयं नन्वसुरासुराश्च यदवो जानासि किं न प्रभो मायावी सहरिर्भवद्वधकृते भावीसुरप्रार्थनात् इत्याकर्ण्य यदो न दोधुनदसौ शौरेश्च सूनो नहन् प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधवरोहिणीं त्वमपि भोः सच्चित्सुखैकात्मकः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः सत्वं कृष्णविधूय रोगपटलीं भक्तिं परां देहि मे आनन्दरूप भगवन्नयितेऽवतारे प्राप्ते प्रदीप्तभवदङ्गनिरीयमाणैः कान्तिव्रजैरिव घनाघनमण्डलैर्ध्याम् आवृण्वते विरुरुचे किल वर्षवेला श्रीकृष्णाय परब्रह्मणे नमः।
नारायण अखिलगुरो भगवन्नमस्ते। सर्वं श्रीकृष्णार्पणमस्तु। सर्वे जना सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु।